जय श्रीमन्नारायण। उत्तर अमेरिकायाम् अर्कन्सा नगरे बेण्टन्विल् क्षेत्रे स्थित श्रीरामानुजदास श्रीमन् वेणुगोपालमहोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। त्रयोदशोऽध्यायः क्षेत्रक्षेत्रज्ञविभागयोगः, सप्तमः श्लोकः। अमानित्वम् अदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यम् आत्मविनिग्रहः। ओम। गीताचार्यः श्रीकृष्ण परमात्मा अर्जुन समेतम् अस्मान् सर्वान् क्षेत्रक्षेत्रज्ञविभागयोगं शिक्षयति। परमात्मा वदति, अर्जुन, यदा आत्मा शरीरे अस्ति तदा आत्मसाक्षात्कारं प्राप्तुम् आवश्यकान् गुणान् अहम् इदानीं वर्णयामि। प्रथमः गुणः अस्ति विनयम् उत अमानित्वम्। शिक्षायाः विषये, धनस्य, वंशस्य वा विषये दम्भं मा कुरु। द्वितीयः अस्ति अदम्भित्वम्। केवलम् अन्यैः प्रशंसितुम् आत्मानम् उत्तमवत् सन्दर्शनं मा कुरु। तृतीयगुणः अहिंसा। मनसा वाचा कर्मणा वा अन्येषां हिंसां मा कुरु। चतुर्थगुणः भवति क्षान्तिः। यदि कोऽपि त्वां हिंसां करोति तं पीडयितुम् उद्युक्तः मा भव। पञ्चमः गुणः भवति आर्जवम्, अर्थात् तव विचारकर्मयोः सुमतिः भवितव्या। षष्ठो गुणः आचार्यसेवा। ज्ञानदायिनम् आचार्यम् आचार्यदेव इति मत्वा भजे। सप्तमः गुणः शास्त्रोक्तानुसारं मनसा वाचा कर्मणा च शुद्धो भव। अष्टमो गुणः स्थिरता उत स्थैर्यम्। रोधान् अपाकृत्य आचार्यस्य उपदेशानुसरणम्। तथा नवमः गुणः आत्मविनिग्रहः। ज्ञानं बुद्धिं च यान् खनन्ति तान् विमोहान् अपाकृत्य आत्मसंग्रहः कर्तव्यः। एवं श्रीकृष्ण परमात्मा अत्र अस्माभिः स्वीकर्तव्यान् गुणान् वर्णयति। श्रीकृष्ण परमात्मनः उपदेशान् ध्यायन्तः वयं सर्वे श्रीकृष्ण परमात्मना वर्णितान् गुणान् वर्धयितुं प्रयत्नं कुर्मः। अस्माकं जीवनं सार्थकं कर्तुं श्रीमन्नारायणे शरणागतिं कुर्वन्तः वयं सर्वे श्रीकृष्ण परमात्मनः वचनानि अनुसरामः। अमानित्वम् अदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यम् आत्मविनिग्रहः। श्रीमद्भगवद्गीतायाः सारांशः, अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः 18 अध्याये 65 श्लोकात् 70 श्लोकेषु 8 विषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् 8 विषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत् करिष्ये वचनं तव
इत्युक्ते हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् 8 विषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्य पूजा, तपः, यज्ञः किमपि नास्ति एव। एताः 8 प्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् 8 प्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि। मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं, मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुगृहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। अमानित्वम्, अदम्भित्वम्, अहिंसा, क्षान्तिरार्जवम्, आचार्योपासनं, शौचं, स्थैर्यम्, आत्मविनिग्रहः। ओम। अमानित्वम्, अदम्भित्वम्, अहिंसा, क्षान्तिरार्जवम्, आचार्योपासनं, शौचं, स्थैर्यम्, आत्मविनिग्रहः।